ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः उत्थानपादनिपदेर्मनुनन्दनस्य याया विभुवसुरिजिर्निधरामभीष्टा अन्मन्या सुनीधि पर्चुरनादृदासा त्वामेव नित्यमगति शरणं गदाभूत् अङ्गेऽपि उत्तमं दं दृष्ट्वा ध्रुव किल शिक्षिपे किल शिशु सुदरं सुरुच्य दुःसन्द्यजा खलु भवद्विमुखैरन्मोहिदेपिदरि पश्यति दार दूरं दुरुक्ति निहद सगदो निजाम्बा वा वि स्वकर्मगदिसन्दरणाय पुंसाम् त्वत्पादमेव शरणं शिशवेशंस आकर्ण्य सोऽपि मानी निरेत्य नगरा किल पञ्चवर्षा संदृष्ट त्वामारराध तपसा मधुकाननान्दे देविषण्णहृदये दे नगरीङ्गदेन श्रीनारदेन परिसान्दिदचित्तवृत्तौ बालत्वदर्पितमनाक्रमवर्धितेन निन्ये कठोरतपसा किल पन्मचमासा तावस्तपो ता बलनिरुच्छ्वसिदे दिगन्ते देवार्थि दस्त्व मुदयल करुनार्ज चेदाँ तुच्चु बचित्यसने लेनमदे पुरस्ताँ आभिर्भ्यभू विदविभो गेरुडाधिरुणाँ तुद्धर्षन प्रमद भारत रेंगितंतं द्रभ्याम गम्य कपोलदेशे संस्पृष्टवानसि तथादरेण तावत् विधविमलं प्रणुवन्दमेन आभाषधास्त्वमवगम्य तदीयभावम् राज्यं